क्रियमाणं वर्तते इति मन्ये, एतावता त्रिंशत् जनानाम् उत्तराणि प्राप्तानि। अस्तु, ये पश्चादपि कर्तुं शक्नुवन्ति। इदानीमहं गच्छामि, आरम्भं करोमि। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। अस्माभिः अद्य अस्माकं लक्षणविषये चर्चा करणीया वर्तते। किञ्चित् अहं ह्यस्तनदिवसे यत् कृतं किञ्चित् तत् शीघ्रं शीघ्रं वदामि, येन भवतां स्मरणं भवेत् ह्यस्तनदिवसे किं जातम् इति। अहं मन्ये मम ध्वनिः श्रूयते एव, न श्रूयते चेत् भवन्तः मां सूचयन्तु। श्रूयते, अस्तु। तर्हि सामान्यस्य विषये अस्माभिः अस्तनदिवसे चर्चा कृता। सामान्यं जातिः, सामान्यस्यैव अपरं नाम भवति जातिः। तद्विविधमस्ति, तत् नित्यमस्ति, एकमस्ति, अनेकसमवेतं भवति। अनेकसमवेतं भवति नाम अनेकेषु समवायसम्बन्धेन तिष्ठति, यथा अनेकेषु घटेषु एक घटत्वं समवायसम्बन्धेन तिष्ठति, अनेकेषु पटेषु पटत्वं समवायसम्बन्धेन तिष्ठन्ति इत्यादि। एतत् सर्वं भवद्भिः ज्ञातमेव भवेत्। परन्तु तत्र यत् ज्ञातव्यं, अपरः ज्ञातव्यः विषयः, एकव्यक्तिमात्रवृत्तिस्तु न जातिः, जातिः एकव्यक्तिमात्रे न तिष्ठति, यथा आकाशत्वं न जातिः। कुतः? आकाशत्वम् आकाशे तिष्ठति, आकाशः एक एव वर्तते, नाना नास्ति। अतः जातिः समुदायवृत्तिधर्मः एकस्मिन् व्यक्तौ न तिष्ठति इति रीत्या आकाशत्वं न जाति, कालत्वं न जाति, दिक्त्वं न जाति। किन्तु आकाशे जाति अस्ति न वा इति प्रश्ने किं वक्तव्यं भवति? आकाशे जाति तिष्ठति, आकाशे द्रव्यत्वं जाति तिष्ठति। पुनश्च जाति सामान्यं द्रव्यगुणे कर्मणि च तिष्ठति, तद्विहाय अन्यत्र न तिष्ठति। अतः सामान्यत्वं न जाति, विशेषत्वं न जाति इत्यादि अस्माभिः ज्ञातं। विशेषस्य तदनन्तरम् अस्माभिः चर्चा कृता। विशेषः अन्त्यः भवति, अन्त्यः अन्ते अवसाने वर्तते इति अन्त्यः। परमाणुषु वर्तते कथम् इति अस्माभिः ज्ञातमेव। नित्यद्रव्यवृत्ति, नित्यद्रव्यं परमाणुः, तत्र विशेषः वर्तते। पुनश्च व्यावर्तनं करोति, परस्परं भेदं साधयति। नित्यद्रव्यवृत्तयो व्यावर्तकः विशेषः इति अन्नं भट्टेन लिखितं वर्तते। अत्र अस्माभिः उदाहरणं दत्तं, घटपटयो कथं भेदः, तत्र घटे घटत्वम् अस्ति, पटे पटत्वम् अस्ति। तर्हि जातिभेदात् घटपटयो भेदः सम्भवति। अत्र द्वयोः घटयोः परस्परं भेदात् वर्णभेदात् सम्भवति, किन्तु अत्र द्वयोः घटयोः भेदः जातिभेदात् वर्णभेदाद् वा न सम्भवति। अतः कथं भेदः इति प्रश्ने, कारणभेदात् अवयवभेदात्, नाम घटस्य अवयवः कपालः, कपालभेदात् घटभेदः। तत्र कथं भेदः? तदवयवभेदात्, कपालिकाभेदात्। तत्र कथं भेदः? तदवयवभेदात्। तत्र कथं भेदः? तदवयवभेदात्। तत्र कथं भेदः? तदवयवभेदात्। पुनः तत्र कथं भेदः? तदवयव परमाणुभेदात्। परमाणुषु परस्परं कथं भेदः इति प्रश्ने, तत्र तदवयवभेदात् इति वक्तुम् इदानीं न शक्यते। तदर्थं तत्र उच्यते, परमाणुषु विशेषाः सन्ति, तर्हि विशेषभेदात् परमाणुभेदः। पुनः प्रश्नः, विशेषे कथं भेदः परस्परं? तदा उक्तं, यथा प्रदीपः स्वयं प्रकाशः उच्यते, परम् अपि प्रकाशयति, स्वात्मानमपि प्रकाशयति, तथैव विशेषः स्वतः एव व्यावृत्त। परमाणुषु अपि परस्परं भेदं साधयति, विशेषेषु अपि परस्परं भेदं साधयति, अतः तत्र विशेषान्तरापेक्षा नास्ति इति रीत्या परमाणुषु विशेषनामकपदार्थः स्वीकृतः। इयं रीतिः वर्तते अस्माभिः ह्यस्तनदिवसे ज्ञाता। विशेषानन्तरं समवायस्य चर्चा अस्माभिः विहिता। पञ्चसु स्थानेषु समवायः भवति, तदस्माभिः ज्ञातमेव। अद्य पुनः सम्बन्धस्य चर्चां, पुनः समयः अवशिष्यश्चेत् अहं करिष्यामि। समवायसम्बन्धः नित्यः भवति, कथम् इति युक्तिः तत्र मया न प्रदर्शिता, तत्र गभीरं चिन्तनम् अपेक्षितं भवति इति रीत्या। अत्र यः समवायस्य विषये ज्ञातव्यविषयः, यः समवायसम्बन्धेन तिष्ठति सः समवेदः इति उच्यते।
यस्मिन् समवाय सम्बन्धेन तिष्ठति स समवाय इति उच्यते। यथा एकम् उदाहरणं मया दत्तमस्ति, गन्धवान् घट इति एकम् उदाहरणं, गन्धः घटे समवाय सम्बन्धेन तिष्ठति। तर्हि गन्धः तिष्ठति अतः गन्धः समवेतः, घटे तिष्ठति अतः घट समवायी। सम्बन्धस्य एकः प्रतियोगी भवति, अपरः अनियोगी भवति। सर्वस्यैव सम्बन्धस्य, न केवलं समवायसम्बन्धस्य। अत्र समवायसम्बन्धस्य उदाहरणे समवायसम्बन्धस्य प्रतियोगी घटः, समवायसम्बन्धस्य अनियोगी क्षम्यतां, समवायसम्बन्धस्य प्रतियोगी गन्धः, समवायसम्बन्धस्य अनियोगी अटः। यः तिष्ठति स तस्य सम्बन्धस्य प्रतियोगी भवति, यस्मिन् तिष्ठति स तस्य सम्बन्धस्य अनियोगी भवति। उदाहरणानि भवद्भिः स्वयं चिन्तनीयानि। तदनन्तरम् अस्माभिः ह्यस्तनदिवसे चर्चा विहिता भावः चतुर्विधः तज्ज्ञातं। प्राग्भावस्य चर्चा कृता, कार्योत्पत्तेः पूर्वं विद्यमानः अभावः प्राग्भावः, घटोत्पत्तेः पूर्वं यः अभावः वर्तते भविष्यति, घटो भविष्यति इति प्रतीत्या वयं यस्य अभावस्य ज्ञानं कुर्मः स अभावः प्राग्भावः। नाशकाले दण्डादिप्रहारादनन्तरं यः अभावः उत्पद्यते तस्य अभावस्य नाम भवति प्रध्वंसाभावः, घटो नष्टः, घटद्वष्टः इत्यादि प्रतीत्या सः अभावः अस्माभिः ज्ञायते। तृतीय अभावः उक्त अस्माभिः अत्यन्ताभावः, नास्ति शब्देन यः अभावः उच्यते। सामान्यतः वयं बहु व्यवहारं कुर्मः, अत्र घटो नास्ति, तत्र घटो नास्ति, गृहे गौ नास्ति। तर्हि यस्य यः प्रतियोगी, प्रतियोगी नाम यस्य अभावस्य प्रतियोगी, तर्हि गृहे गौ नास्ति, गवाभावः अत्र अस्माभिः विचार्यते, तर्हि गौ प्रतियोगी। तर्हि गौ कुत्रचित् अन्यत्र अस्ति, अन्यत्र देशे अन्यत्र काले, परन्तु अत्र नास्ति। तर्हि यः कोऽपि पदार्थः कुत्रचित् अन्यत्र स्थितः प्रसिद्धः वर्तते, तस्य पदार्थस्य कुत्रचित् अन्यत्र अन्यस्मिन् देशे काले अवर्तमानदशायाम् अस्माभिः यः शब्दप्रयोगः क्रियते, अत्र घटो नास्ति, पटो नास्ति, गौ नास्ति इत्यादि व्यवहारः क्रियते, तेन व्यवहारेण यः अभावः विषयीक्रियते, ज्ञायते, तस्य अभावस्य नाम भवति अत्यन्ताभावः। वायुरूपं नास्ति, भूतले घटो नास्ति इत्यादि। परस्परं यः अभावः अन्योन्या सह अन्योन्याभावः भेदशब्देन ज्ञायते परस्परं भेदः, घटः न पटः, गृहं न गौ इत्यादि, न इति प्रतीत्या यः अभावः अस्माभिः ज्ञायते तस्य अभावस्य नाम भवति अन्योन्याभावः। प्राग्भावस्य लक्षणम् अस्माभिः कृतम् अनादिशान्तः, प्राग्भावः अनादि अस्ति, तस्य आदिः नास्ति, उत्पत्तिः नास्ति, किन्तु अन्तः भवति प्राग्भावस्य, यदा कार्यम् उत्पद्यते तदा प्राग्भावः विनश्यति। पुनः प्रध्वंसाभावः उत्पद्यते, घटे दण्डप्रहारादि अनन्तरं प्रध्वंसाभावः उत्पन्न, तत् उत्पन्न प्रध्वंसाभावः अनन्तकालपर्यन्तं तिष्ठति, पुनः तस्य नाशः न भवति। किन्तु अत्र यत् एकं ज्ञातव्यं, प्रध्वंसाभावः नित्यः अनित्यः वा इति प्रश्ने सति बहवः विचारयन्ति प्रध्वंसाभावः नित्यः इति, तन्न नित्य नाम यः कदापि नोत्पद्यते न कदापि विनश्यति। प्रध्वंसाभावः यद्यपि न विनश्यति, अनन्तकालपर्यन्तं तिष्ठति, किन्तु पूर्वं नासीत्, तस्य उत्पत्तिकाल इतः आरब्धः इति तस्य सीमा वर्तते, अतः प्रध्वंसाभावः अनित्यः भवति, नित्यः न भवति। अत्यन्ताभावः नित्यः अस्ति, अन्योन्याभावोऽपि नित्यः भवति, यस्य अभावः सः प्रतियोगी उच्यते इत्यादि अस्माभिः चर्चा ह्यस्तनदिवसे विहिता। इदानीम् अद्य अस्माकं पञ्चमं व्याख्यानं वर्तते, वयं लक्षणस्य विषये चर्चां कुर्मः, यतोहि इदं शास्त्रं लक्षणशास्त्रमपि विद्यते। लक्षणप्रयोजन किमस्ति, लक्षणप्रमाणाभ्यां वस्तुसिद्धिः न तु प्रतिज्ञामात्रेण इति नियमः अस्ति। तर्हि वयं यस्य यस्य पदार्थस्य चर्चां कुर्मः तस्य लक्षणं कुर्मः। तर्हि सर्वप्रथमं लक्षणस्य लक्षणं करणीयम्। यदा लक्षणस्य चर्चा क्रियते तर्हि लक्षणस्य किं लक्षणम् इति ज्ञातव्यं भवति, लक्षणं किम् उच्यते। तदा अहम् अत्र ग्रन्थकारः वदति, असाधारणधर्मो लक्षणम्, अयं शब्दः सम्यक्तया ज्ञातव्यः, असाधारणधर्मो लक्षणम्। एतेन किं ज्ञायते, धर्मः द्विविधः भवति, एकः साधारणधर्मः, एकः असाधारणधर्मः। तर्हि यः साधारणधर्मः भवति सः धर्मः लक्षणं नोच्यते, यश्च असाधारणधर्मः भवति स एव धर्मः लक्षणम् उच्यते। तर्हि तत् किं, कः असाधारणधर्मः इति प्रश्ने तत्र वयं वदामः, तन्मात्रवृत्तिधर्मः असाधारणधर्मः। तन्मात्रवृत्तिधर्मः असाधारणधर्मः, तन्मात्रवृत्तिः तस्मिन् एव वर्तते, वृत्तिनाम वर्तते। यस्य चर्चा अस्माभिः क्रियते तत्रैव वर्तमानो यः धर्मः स असाधारणधर्मः। किन्तु अत्र अयं प्रश्नः आगच्छति, धर्मशब्दस्य कः अर्थः, पूर्वं धर्मशब्दस्य अर्थं वयं जानीमः, तदनन्तरमेव कः साधारणधर्मः, कः असाधारणधर्मः इति ज्ञातुं शक्नुमः। तर्हि धर्मशब्दस्य को अर्थः,
तरी धर्मशब्दस्य स्थलभेदेन भिन्न भिन्न अर्थः भवति इदम् अस्माभिः सम्यक् ज्ञातव्यम्। अत एव पारिभाषिकशब्दः धर्मशब्दः आरम्भे प्रथमव्याख्याने अस्माभिः यदा चर्चा विहिता तदा महर्षि कणादेन किमुक्तमासीत्, यतो भिदय निःश्रेष सिद्धिश धर्मः इति धर्मस्य व्याख्यानम् अस्माभिः तस्मिन् दिवसे विहितम्। बहुत्र मनुना धर्मस्य दशलक्षणानि उक्तानि सन्ति, एवं वेदविहितकर्मजन्यो धर्मः इति तर्कसङ्ग्रहे लिखितं वर्तते। परन्तु अत्र धर्मशब्देन लक्षणे असाधारण धर्मो लक्षणम् इत्यत्र यः धर्मशब्दः प्रविष्टः तत्र धर्मशब्दस्य कः अर्थः? यः तिष्ठति सः धर्मः इदं ज्ञातव्यं। यः तिष्ठति सः धर्मः, यथा भूतले घटः तिष्ठति, अतः भूतले घटः तिष्ठति। यः तिष्ठति, कः तिष्ठति? घटः तिष्ठति भूतले, अतः घटः भूतलस्य धर्मः। घटे किं तिष्ठति? घटे जलं तिष्ठति, जलम् अस्ति घटे, अतः जलं घटस्य धर्मः। घटे घटत्वमपि अस्ति, तर्हि घटत्वं घटस्य धर्मः, मनुष्यस्य धर्मः मनुष्यत्वं। पृथिव्यां गन्धः अस्ति, तर्हि गन्धः पृथिव्या धर्मः। एवं रीत्या यः कोऽपि तिष्ठति स सर्वोऽपि धर्मपदेन उच्यते। अतः इदानीं धर्मशब्दस्य अर्थः अस्माभिः ज्ञातः। इदानीम् असाधारणधर्मः कः? तर्हि तन्मात्रवृत्तिधर्मः असाधारणधर्मः, तन्मात्रवृत्तिधर्मः असाधारणधर्मः। इदानीं यथा वयं पश्यामः घटे घटत्वमपि वर्तते, तर्हि घटत्वमपि घटस्य धर्म, घटे द्रव्यत्वमपि वर्तते, यतोहि घटः द्रव्यं, द्रव्यत्वमपि घटस्य धर्म, घटे पृथिवीत्वमपि वर्तते, घटः पृथिवी गन्धवती पृथिवी, तर्हि पृथिवीत्वमपि घटस्य धर्म। तर्हि इदानीं वयं पश्यामः घटे किमस्ति? घटे घटत्वमपि अस्ति, घटे पृथिवीत्वमपि अस्ति, घटे द्रव्यत्वमपि अस्ति, तर्हि घटस्य धर्म घटत्वमपि, घटस्य धर्म पृथिवीत्वमपि, घटस्य धर्म द्रव्यत्वमपि। किन्तु घटत्वं घटस्य असाधारणधर्मः, केवलं घटत्वं घटे एव तिष्ठति, घटं विहाय अन्यत्र न तिष्ठति। किन्तु पृथिवीत्वं तु घटे अस्ति, किन्तु पटेपि अन्यत्र घटभिन्नपृथिव्यामपि पृथिवीत्वं वर्तते। इति रीत्या किं ज्ञायते? पट पृथिवीत्वं घटस्य साधारणधर्मः न तु असाधारणधर्मः। तन्मात्रवृत्तिधर्मः नास्ति, अन्यत्रापि वर्तते, अतः पृथिवीत्वं घटस्य लक्षणं न भवति। एवम् अहं मन्ये एतावता अस्माभिः लक्षणं ज्ञातं, लक्षणस्य लक्षणं ज्ञातं सामान्यरूपेण। अत्र तु वयं चर्चां करिष्यामः असाधारणधर्मो लक्षणम् इति ज्ञातम्। असाधारणधर्मः कः इत्युक्ते? तन्मात्रवृत्तिधर्मः असाधारणधर्मः। धर्मः कः इत्युक्ते? यः तिष्ठति सः धर्मः। इदानीम् अग्रे गच्छामः। उदाहरणं स्वीकुर्मः। उदाहरणं गन्धवत्वं पृथिव्याः लक्षणम् अथवा गन्धः पृथिव्याः लक्षणम्। अत्र मया गन्धः पृथिव्याः लक्षणम् इति लिखितं वर्तते, अथवा गन्धवत्वं पृथिव्याः लक्षणम् इति वयं वक्तुं शक्नुमः। किमर्थं गन्धवत्वम्? अत्र गन्धशब्दात् पूर्वम् अस्माभिः मधुप्रत्ययः विहितः गन्धवत्, तदनन्तरं गन्धवतः भावः गन्धवत्वं, भावप्रत्ययः विहितः त्वप्रत्ययः। तर्हि मधुप्रत्ययानन्तरम् इति यदा भावप्रत्ययः विधीयते, गन्धवत्वं कटवत्वं पटवत्वं रूपवत्वं, तत्र मधुवन्तात् विहितः भावप्रत्ययः प्रकृत्यर्थं गमयति। तर्हि यः प्रकृत्यर्थः स एव अर्थः मधुवन्तात् विहितस्य प्रत्यान्तपदस्य। अतः अर्थात् गन्धवत्वशब्देन गन्धशब्देन यः अर्थः उच्यते स एव अर्थः गन्धवत्वशब्देनापि उच्यते। अतः ग्रन्थे किं भवति? गन्धवत्वं पृथिव्या लक्षणम् इति लिखितं भवति, किन्तु क्वचित् गन्धः पृथिव्या लक्षणम् इत्यपि लिखितं भवति। अतः तत्र सञ्चयः न करणीयः, यतोहि अर्थभेदः नास्ति। किन्तु श्रवणे किं भवति? गन्धवत्वं पृथिव्या लक्षणम् इति श्रवणे तत्र किञ्चित् सौष्ठवं भवति, अतः वाक्यालङ्काररूपेणापि तत् वयं स्वीकर्तुं शक्नुमः। तत् गन्धवत्वं पृथिव्या लक्षणम् इति प्रायः उच्यते, परन्तु गन्धवत्वम् इत्यस्य अर्थः गन्ध एव भवतु नाम। त इदानीं पश्यन्तु गन्धः पृथिव्या लक्षणम् अथवा गन्धवत्वं पृथिव्या लक्षणम् इति अस्माभिः विहितम्। तत्र लक्षणं किं? लक्षणमस्ति गन्धवत्वं। लक्षणस्य लक्षणं किम् अस्ति? असाधारणधर्मो लक्षणम्। अर्थात् गन्धवत्वम् इति असाधारणधर्मः, तर्हि लक्षणं यदि न असाधारणधर्मः तर्हि न लक्षणं। तर्हि तद् द्रष्टव्यम् अस्माभिः, परीक्षणं करणीयं गन्धवत्वं पृथिव्याः असाधारणधर्मः अस्ति न वा। तर्हि वयं जानीमः गन्धः केवलं पृथिव्यां वर्तते, पृथिवीं विहाय गन्धः अन्यत्र न वर्तते, सर्वत्र पृथिव्यां गन्धः वर्तते, अतः गन्धः पृथिव्यः असाधारणधर्मः वर्तते, अतः गन्धवत्वं पृथिव्याः लक्षणं भवितुं शक्नोति।
द्वितीय उदाहरण अस्माभिः दत्तं वर्तते शासनावत्तं गोलक्षणं। शासना शासना शब्दस्य अर्थः तत्र गोसु गलकम्बलं भवति, तदेव पदार्थः शासनपदेन उच्यते। तर्हि शासना गोसु भवति, सर्वेषु गोसु भवति, गां विहाय अन्यत्र शासना न भवति। अतः शासना अथवा शासनावत्त्वं गोः असाधारणधर्म इति रीत्या शासनावत्त्वं गोः लक्षणम्। अहं मन्ये एतावता भवद्भिः लक्षणस्य परिभाषा सामान्यरूपेण ज्ञाता। अत्र एवं गुणवत्ता गुणः इति प्रश्नः आगतः अस्ति, सम्यक्। गुणवत्ता गुणः गुणवत्त्वम् इति वक्तुं शक्यते, गुणवत्ता इति वक्तुं शक्यते। इदानीम् अग्रे गच्छामि अहं। लक्षणस्य अपरं लक्षणं यत् प्रसिद्धं लक्षणम् अव्याप्ति अतिव्याप्ति असम्भवरूपदोषत्रयरहितो धर्मः लक्षणम्। एकस्तु लक्षणस्य लक्षणम् अस्माभिः उक्तम् असाधारणधर्मो लक्षणम् इति। अपरं यद् लक्षणमस्ति प्रसिद्धम् अव्याप्ति अतिव्याप्ति असम्भवरूपदोषत्रयरहितो धर्मः लक्षणम्। दोषत्रयरहितो धर्मलक्षणं नाम लक्षणं तथा भवेत् यस्मिन् दोषाः न स्युः। तर्हि के दोषाः सम्भवन्ति लक्षणे? तर्हि त्रयः दोषाः लक्षणे सम्भवन्ति प्रायः मुख्यरूपेण, अन्येपि दोषाः भवन्ति परन्तु एते मुख्याः दोषाः। एतद् विशिष्टं लक्षणं लक्षणं न भवति। अन्ये चक्रकादयो दोषाः भवन्ति, तेषां प्रकारान्तरेण समाधानं कर्तुं शक्नुमः, अतः तेषां मुख्यत्वेन गणना नास्ति। एते त्रयः दोषाः यत्र भवन्ति तत् लक्षणमेव न वक्तुं शक्यते। अतः अव्याप्ति अतिव्याप्ति असम्भवरूप दोषत्रय रहितः यः धर्मः भवति तदेव लक्षणं भवति। यद्यपि अत्र प्रतिभाति लक्षणस्य लक्षणद्वयम्, एकम् असाधारणधर्मो लक्षणम्, अपरं दोषत्रयरहितो धर्मलक्षणं, किन्तु यदा वयं तत्र दोषत्रयाणां चर्चां करिष्यामः, पुनः कीदृशः धर्मः दोषत्रयरहितः भवति इति वयं विचारं करिष्यामः, तदनन्तरम् अन्ततः निर्णयरूपेण किं ज्ञास्यामः, द्वयोर्लक्षणयोः वस्तुतः तात्त्विकरूपेण भेदः नास्ति। अस्तु, अहम् उदाहरणद्वारा इदानीम् अस्माभिः किं ज्ञातव्यं, का नाम अव्याप्ति, का नाम अतिव्याप्ति, असम्भवदोषः कः इति प्रश्नः इदानीम् अस्ति। यतो यावत्पर्यन्तं तेषां दोषत्रयाणां परिचयः न जायते तावत्पर्यन्तं दोषत्रयरहितो धर्मः लक्षणम् इत्यपि वयं ज्ञातुं न शक्नुमः। अतः इदानीं तेषां परिचयं कुर्मः। प्रथमः दोषः वर्तते अव्याप्तिः। तर्हि अव्याप्तिदोषस्य अपि लक्षणं ज्ञातव्यम्। इदानीं लक्षणं सर्वत्र लक्षणं चलति, तर्हि अव्याप्तिदोषस्य किं लक्षणं? तदा उच्यते लक्ष्यैकदेशावृत्तित्वम् अव्याप्तिः। लक्ष्य एकदेश अवृत्तित्वं, लक्ष्यस्य एकस्मिन् देशे एकस्मिन् भागे यदि लक्षणं न तिष्ठति चेत् तस्मिन् लक्षणे अव्याप्तिदोषः भवति, अव्याप्तिदोषः। अत्र पश्यन्तु उदाहरणमस्ति अस्माभिः कृतं वर्तते, यथा सुगन्धवत्त्वं पृथिव्या लक्षणम् इति अस्माभिः कृतं वर्तते। सुगन्धवत्त्वं पृथिव्या लक्षणम्। अत्र पृथिवी इति अस्माभिः एकं चित्रं निर्मितम्। एतत् सर्वः अस्माकं लक्ष्यः सम्पूर्णपृथिवी। तस्मिन् एकस्मिन् भागे सुगन्धः अस्ति, समग्रपृथिव्यां सुगन्धः नास्ति, कुत्रचित् दुर्गन्धोऽपि वर्तते। अतः अस्माकम् इदानीं किं द्रष्टव्यं, लक्ष्यम् अस्माभिः किं कृतं वर्तते? अत्र अहं मन्ये कश्चन मम स्क्रीन् मध्ये किमपि करोति वा, एवं मास्तु यदि कश्चन किं करोति चेत्। अत्र सुगन्धवत्त्वं पृथिव्या लक्षणम् इति अस्माभिः पृथिव्या लक्षणं निर्मितं। तर्हि अत्र लक्ष्यं किं, लक्षणं किम् इति प्रथमं ज्ञातव्यम्। अत्र प्रायः ज्ञायते एव, अत्र सुगन्धवत्त्वम् अथ सुगन्धः इति लक्षणभागः, पृथिवी इति लक्ष्यभागः। पृथिवी लक्ष्यीभूता, सुगन्धवत्त्वं लक्षणं। तर्हि अस्माकं लक्ष्यमस्ति सम्पूर्णपृथिवी। तत्र एकस्मिन् भागे क्वचिद् सुगन्धः अस्ति, किन्तु सर्वत्र सुगन्धः नास्ति। तर्हि लक्ष्यस्य एकदेशे दुर्गन्धित यथा कुत्र अस्ति इत्युक्ते पुष्पादौ, घृतादौ सुगन्धः अस्ति, तर्हि अतः तत्र सुगन्धवत्त्वं लक्षणं गच्छति। किन्तु दुर्गन्धितपृथिवी अपि पृथिवी एव,
तदपि अस्माकं लक्ष्यमेव वर्तते, किन्तु तत्र सुगन्धः इति लक्षणं न गच्छति, अतः लक्ष्यस्य एकदेशे लक्षणं न गच्छति इति कृत्वा अत्र अव्याप्तिदोषः भवति, अतः इदं लक्षणं सम्यक् नास्ति, वयम् एतत् लक्ष्यं कर्तुं न शक्नुमः। अहं मन्ये एतावता एतत् अव्याप्तेः लक्षणं सम्यक् ज्ञातव्यं, लक्ष्यैकदेशा वृत्तित्वं, लक्ष्यस्य एकदेशे अवृत्ति न वर्तते चेत् तल्लक्षणं न लक्षणं, कुतः तत्र अव्याप्तिदोषो वर्तते। वयम् उदाहरणान्तराणि अपि चिन्तयिष्यामः। इदानीम् अतिव्याप्तेः लक्ष्यं कुर्मः। द्वितीयम् अतिव्याप्तिः, अतिव्याप्तेः लक्ष्यमस्ति लक्ष्यवृत्तित्वे सति अलक्ष्यवृत्तित्वम् अतिव्याप्तिः, लक्ष्यवृत्तित्वे सति अलक्ष्यवृत्तित्वं, लक्ष्ये अपि वर्तते तद्विहाय अलक्ष्यमेव इति लक्षणम्, अति न अतिव्याप्ति, यदा भवन्तः पश्य अव्याप्तिः नाम किम्, अव्याप्ति व्याप्तिः नास्ति, सर्वत्र व्याप्तिर्भवेत्, व्याप्तता भवेत्, अ इति न्यूनता अस्ति, सर्वत्र व्याप्तता नास्ति। इदानीम् अतिव्याप्ति, व्याप्तिः अस्ति, व्याप्तता वर्तते, किन्तु अतिरिक्तस्य अपि वर्तते। यदा पात्रे जलं देयं, पात्रे तु स्थापितं, किन्तु तत् अधिकं स्थापितं, भूमौ अपि पतितं, तर्हि तत्र अतिव्याप्तिदोषः। यथा अत्र उदाहरणम् अस्माभिः दीयते, रूपवत्त्वं पृथिव्याः लक्षणम्। अत्र लक्ष्या पृथिवी, लक्षणमस्ति रूपवत्त्वं नाम रूपम्। इदानीं पश्यन्तु रूपं कुत्र भवति, रूपं गुणः त्रिषु द्रव्येषु अस्ति, पृथिव्यां जले तेजसि च, तर्हि पृथिव्यामपि रूपम् अस्ति, जले अपि रूपम् अस्ति, तेजसि अपि रूपं वर्तते। अस्माकं लक्षीभूता पृथिवी, तत्र रूपं वर्तते, सर्वत्र पृथिव्यां रूपम् अस्ति, अतः अव्याप्तिदोषस्य सम्भावना अत्र नास्ति। किन्तु रूपं तु लक्ष्यभिन्ने अलक्ष्ये, जले अपि वर्तते, तेजसि अपि वर्तते, तर्हि लक्ष्ये अपि वर्तते, अलक्ष्ये अपि वर्तते, तर्हि लक्ष्यवृत्तित्वे सति अलक्ष्यवृत्तित्वं, तर्हि तथा तादृशं लक्षणं यत् लक्ष्ये अपि वर्तते अलक्ष्ये अपि वर्तते, तद् लक्ष्यं न भवति, तद्दुष्टं भवति, तद्दुष्टं लक्षणं, दोषग्रस्तं लक्षणम्, अतः अत्र अतिव्याप्तिदोषो वर्तते, अतः इदमपि लक्षणम् अस्माभिः त्यज्यते। तृतीयं लक्षणमस्ति असम्भवस्य लक्षणं, लक्ष्यमात्रा वृत्तित्वम् असम्भवः, लक्ष्यमात्रे अवर्तते, लक्ष्यमात्रे समग्रलक्ष्ये सम्पूर्णे लक्ष्ये यद् लक्ष्यं न वर्तते, तथा लक्ष्यम् अस्माभिः निर्मितं यद् लक्ष्यं लक्ष्ये नैव वर्तते, एकस्मिन् भागेपि न वर्तते, तर्हि तत्र असम्भवः, सम्भावना एव नास्ति। यथा एकं लक्षणम् अस्माभिः निर्मितं ज्ञानवत्त्वं पृथिव्याः लक्षणं, ज्ञानवत्त्वं पृथिव्याः लक्षणं। पश्यन्तु ज्ञानं कुत्र भवति, ज्ञानम् आत्मनि, ज्ञानाधिकरणम् आत्मा, आत्मनि ज्ञानं तिष्ठति, जीवात्मनि परमात्मनि च ज्ञानं तिष्ठति। किन्तु अस्माभिः लक्षणं निर्मितं, कस्य लक्षणं निर्मितं, पृथिव्याः लक्षणं निर्मितम्, अस्माकं लक्ष्यीभूता पृथिवी, तस्याः पृथिव्याः लक्षणं निर्मितं ज्ञानवत्त्वं, यदि तद् ज्ञानवत्त्वं कुत्र अस्ति, आत्मनि अस्ति, आत्मनि भवतु न वा सा वस्तुतः कुत्रापि भवतु, अस्माकं लक्ष्ये वर्तते न वा, तर्हि लक्ष्यीभूता पृथिवी, तत्र पृथिव्यां कुत्रापि एकस्मिन् घटे वा पटे वा कुत्रापि तल्लक्षणं नास्ति, तर्हि लक्ष्यमात्रे लक्षणस्य असत्त्वात् अत्र असम्भवदोषः वर्तते, अतः इदमपि लक्षणं साधु नास्ति, तद् लक्षणम् अस्माभिः त्यज्यते। तर्हि इदानीं प्रश्नः, तर्हि तल्लक्षणं किं, यत्र अव्याप्तिदोषोऽपि नास्ति, अतिव्याप्तिदोषोऽपि नास्ति, असम्भवदोषोऽपि नास्ति, तादृशदूषणत्रयरहितो धर्मः लक्षणं, तादृशं लक्षणम् अस्ति गन्धवत्त्वं पृथिव्याः लक्षणं, स एव धर्म असाधारणधर्म। यः दूषणत्रयरहितो धर्मः भवति स एव असाधारणधर्मः भवति, अथवा यश्च असाधारणधर्मः भवति स एव दूषणत्रयरहितो धर्मः भवति इति रीत्या, यद्यपि लक्षणद्वयम् इव प्रतिभाति, किन्तु उभयस्यैव लक्षणस्य तात्पर्यं समानमेव वर्तते। गन्धवत्त्वं पृथिव्याः लक्षणम् इदं एतद् वयं किञ्चित् परं पुनः एतस्य विश्लेषणम् अहं करिष्यामि। इदानीं सामान्यरूपेण गन्धः सर्वत्र पृथिव्यां वर्तते एव इति रीत्या, गन्धः पृथिव्याः असाधारणधर्मः वर्तते, अतः असाधारणधर्मत्वात् गन्धवत्त्वं पृथिव्याः लक्षणम्, अतः गन्धः असाधारणधर्मः वर्तते, अथवा अव्याप्ति अतिव्याप्ति असम्भवरूपं दोषत्रयरहितो धर्मोऽपि वर्तते, अतः गन्धवत्त्वं पृथिव्याः लक्षणम्। श्रीमाणं वर्तते एव भवद्भिः सम्यक्तया। एवं केचन प्रश्नाः सन्ति वा, अहं
चैट बॉक्स मध्ये पश्यामि अस्तु तत्र प्रश्नः न सन्ति दोषत्रयकः इति प्रश्नः अस्ति तत् मया उक्तमेव अग्रे गच्छामि अहम् इदानीम् अहम् एकम् उदाहरणान्तरं स्वीकरोमि यत् प्रसिद्धम् उदाहरणम् अस्ति अत्र एतत्तु अव्याप्तिदोषोऽपि नास्ति अत्र अतिव्याप्तिदोषोऽपि नास्ति असम्भवदोषोऽपि नास्ति एतद् बहु प्रसिद्धम् उदाहरणं तर्कसङ्ग्रहे लिखितं वर्तते गौः लक्षणं सर्वत्र बालकाः यदा आगच्छन्ति पठनार्थं गौः लक्षणं प्रथमतः अस्माभिः पाठ्यते कपिलत्वं गोलक्षणं कपिला गौ भवति कपिलशब्दस्य कः अर्थः इत्यत्रापि मतान्तराणि सन्ति केचन वदन्ति कपिल इति एकः वर्णविशेषः तर्हि तादृशवर्णविशेषः यस्मिन् गवी अस्ति सा गौ कपिला गौ सा गौ अथवा स गौ गौ शब्दः पुल्लिङ्गे भवति एव गोवत्सस्य गोवंशस्य वाचकः गोशब्दः अतः कपिला गौ कपिलवर्णः केचन वदन्ति कपिला इति एका जातिः गोषु तत्र जातयः भवन्ति तर्हि कपिलागौ इति जातिविशेषः यस्य जातिविशेषस्य गोः दुग्धं यस्याः जातिविशेष तस् दुग्धं यज्ञेषु प्रयुज्यते इति मतभेदः भवतु यत्किमपि भवतु तेन अस्माकं चिन्ता नास्ति किन्तु गौ इति कथनेन केवलं कपिला एव गौ न भवति शुक्लावि गौ भवति तद्भिन्नावि गौ भवति अन्यजातीयविशिष्टावि गौ भवति यदि कश्चन वदति कपिलत्वं गोलक्षणं तर्हि कपिलत्वं कपिल गोषु वर्तते लक्ष्यस्य एकदेशे तल्लक्षणं वर्तते किन्तु तद्भिन्न गोषु तल्लक्षणं नास्ति लक्ष्यस्य एकदेशे लक्षणं वर्तते लक्ष्यस्य एकदेशे लक्षणं न वर्तते तर्हि लक्ष्यैकदेश आवृत्तित्वात् अत्र अव्याप्तिदोषः वर्तते इति तल्लक्षणम् अस्माभिः त्यज्यते द्वितीयं लक्षणं प्रसिद्धं शृङ्गित्वं गोलक्षणं शृङ्गम् अस्यास्ति शृङ्गी शृङ्गी अस्ति गौ शृङ्गम् अस्यास्ति शृङ्गी तर्हि यस्य शृङ्गम् अस्ति सः शृङ्गी भवति गौ शृङ्गी अस्ति तर्हि गवि शृङ्गित्वं वर्तते सम्यगेव सर्वेषु गोषु शृङ्गित्वं वर्तते सर्वासु गोषु शृङ्गित्वं वर्तते किन्तु तद्भिन्ने मृगे मृगः हरिणादौ महिष्यादौ अपि शृङ्गित्वं वर्तते तर्हि लक्ष्येपि वर्तते लक्ष्यभिन्नेपि वर्तते अतः लक्ष्यवृत्तित्वे सति अलक्ष्यवृत्तित्वम् अतिव्याप्तेः लक्षणम् अत्र अतिव्याप्तिदोषः वर्तते अतः शृङ्गित्वमपि न गोर्लक्षणं तस्य अतिव्याप्तिग्रस्तत्वात् तृतीयम् एकसफवत्वं गोर्लक्षणं सफ सफपदेन तत्र हिन्दीभाषायां खुर इति खुरपदवाच्यं यद् भवति गोः एकस्मिन् पादे सफद्वयं भवति अश्वस्य एकः सफ भवति अतः एकसफवत्वं गोः लक्षणं यदा अस्माभिः क्रियते कस्मिन्नपि गवी अथवा कस्यामपि गवी एकसफवत्वं न भवति लक्ष्यमात्रे समग्रेपि लक्ष्ये एकसफवत्वं लक्षणं न तिष्ठति इति कृत्वा लक्ष्यमात्रावृत्तित्वात् असम्भवदोषः अतः कपिलत्वमपि गोलक्षणं न भवितुं शक्नोति शृङ्गित्वमपि गोलक्षणं भवितुं न शक्नोति एकसफवत्वमपि गोलक्षणं भवितुं न शक्नोति इदानीं तर्हि किं लक्षणं गोः तदा उच्यते शासनावत्वं गोलक्षणं शासना यत्र तत्र गला गलकम्बलम् इति वयं वदामः तत्र गोः मुखदेशे अधः गलप्रदेशे यः चर्मः दृश्यते स एव चर्मविशेषः शासनापदवाच्यः भवति तर्हि शासना गोषु एव वर्तते अन्येषु पशुषु शासनावत्वं न भवति इति शासनावत्वं गोः असाधारणधर्मः सर्वेषु गोषु तिष्ठति अतः शासनावत्वं गोः लक्षणम् इति एवं यदा लक्षणं वयं कुर्मः अत्र अव्याप्तिदोषोऽपि नास्ति अतिव्याप्तिदोषोऽपि नास्ति असम्भवदोषोऽपि नास्ति इति कृत्वा दोषत्रयरहितो धर्मः लक्षणं शासनावत्वं गोः लक्षणम् इदानीम् अहम् एकं प्रश्नं पृच्छामि भवन्तः चाट् बाक्स् मध्ये तस्य उत्तरं लिखन्तु संक्षेपेण मम प्रश्नः अस्ति शृङ्गित्वं गोलक्षणम् इति लक्षणं मया कृतम् एवं मम प्रश्नः अस्ति शृङ्गित्वं गोलक्षणम् एवं लक्षणं यदि वयं कुर्मः तर्हि अतिव्याप्तिदोषः भवति एतावत् भवता ज्ञातमेव मम प्रश्नः अस्ति अतिव्याप्तिदोषः कुत्र भवति कुत्र भवद्भिः लेखनीयं कुत्र इति अत्र इति उत्तरं लेखनीयं मम प्रश्नः अस्ति शृङ्गित्वं गोलक्षणम् इति यदि वयं लक्ष्यं कुर्मः तर्हि अतिव्याप्तिदोषः भवति कुत्र भवति यत् चाट् बाक्स् मध्ये लिखितं समर्थः ते एव लिखन्तु सर्वे लिखन्तु इति नास्ति प्रश्नः अवगतः एव भवेत् शृङ्गित्वं गोलक्षणमिति वयं कुर्मः तदा कुत्र अतिव्याप्ति
उत्तराणि आगच्छन्ति सन्ति अहं पश्यामि किञ्चित् अस्तु तत्र उत्तराणि आगतानि केषाञ्चित् सम्यक् उत्तराणि सन्ति लक्षणे लक्षणे इति वक्तव्यं लक्षणे दोषः कस्मिन् लक्षणे शृङ्गित्वम् इति लक्षणे अतिव्याप्तिः मृगे अतिव्याप्ति महिषादौ अतिव्याप्ति इति न यदा गोः शृङ्गित्वं लक्षणम् इति वयं वदामः तदा मृगे अतिव्याप्ति महिषादौ अतिव्याप्ति इति न वक्तव्यं किं वक्तव्यं शासनावत्त्वम् इति शृङ्गित्वम् इति लक्षणं वर्तते लक्षणे दोषः कश्चित् लिखितं वर्तते लक्षे दोषः लक्षणेव दोषः भवति दोषः सर्वदैव लक्षणे भवति यतो हि अस्माभिः किं वयं किं कुर्मः पश्यन्तु कथम् एवम् अहं वदामि अस्माभिः लक्षणं निर्मितं किं लक्षणं निर्मितं शृङ्गित्वं गोलक्षणं तर्हि लक्षणं केन निर्मितं लक्षणम् अस्माभिः निर्मितं लक्षणं किं निर्मितं शृङ्गित्वम् इति लक्षणं निर्मितं कस्य लक्षणं गोलक्षणं किन्तु वयं यदा जानीमः अत्र अतिव्याप्तिदोषो वर्तते तर्हि वयं किं कुर्मः यदि लक्षे दोषः स्यात् यदि महिष्यादौ अतिव्याप्तिः मृगे वा अतिव्याप्तिः स्यात् तर्हि मृगादीनां शृङ्गकर्तनं करणीयं खलु यतोहि तत्र दोषः अस्ति एवं क्रियते वा नैव तथा नैव क्रियते अस्माभिः किं क्रियते लक्षणस्य परित्यागः क्रियते शृङ्गित्वं लक्षणं त्यज्यते तं लक्षणं परित्यज्य शासनावत्तं गोलक्षणमिति वयं स्वीकुर्मः तर्हि यस्य दोषः भवति तस्यैव परित्यागः भवति तर्हि शृङ्गित्वं गोलक्षणं क्रियते चेत् शृङ्गित्वम् इति लक्षणे अतिव्याप्तिदोषः भवति कपिलत्वं गोलक्षणम् इति क्रियते चेत् कपिलत्वलक्षणे अव्याप्तिदोषः एकसभवत्वं गोलक्षणम् इति क्रियते चेत् एकसभवत्वलक्षणे असम्भवदोषः लक्षणे दोषः एते लक्षणदोषः न तु लक्ष्यदोषः लक्ष्ये दोषः नास्ति एव मृगः तत्र तृणं खादति तस्य को दोषः लक्षणम् अस्माभिः निर्मीयते तर्हि लक्षणस्य दोषः न तु मृगादीनां दोषः एवं यदा ग्रन्थे एवं लिखितं भवति ये बालकाः पठितुम् आगच्छन्ति महिषादौ अतिव्याप्ति इति ग्रन्थे लिखितं भवति तेषां तत्र दोषः नास्ति किन्तु यत्र ग्रन्थे लिखितं भवति तर्हि तस्य व्याख्यानं कथं कुर्मः यदि कुत्रचित् लिखितमस्ति महिष्यादौ अतिव्याप्ति तदा किं वक्तव्यं महिष्यादौ लक्षणगमनात् अतिव्याप्ति लक्षणे अतिव्याप्ति महिष्यादौ अलक्षे लक्षणगमनात् अतिव्याप्ति अत्रापि वयं वक्तुं शक्नुमः मृगे अतिव्याप्ति तर्हि मृगे अतिव्याप्ति कथं नैव मृगे अतिव्याप्ति मृगे लक्षणगमनात् लक्षणे अतिव्याप्ति एते दोषाः सर्वदैव लक्षणदोषाः लक्षणे एव भवन्ति अतः वयं तानि लक्षणानि परित्यज्य नवीनानि लक्षणानि नवीनं लक्षणं कुर्मः अस्तु एतद् अवगतमेव भवेत् अत्यन्तं सामान्यः विषयः किन्तु ज्ञातव्यः विषयः अस्तु इदानीं लक्षणस्य प्रयोजनं किमर्थं वयं लक्षणं कुर्मः लक्षणदोषः ज्ञातः लक्षणस्य लक्षणं ज्ञातं किमर्थं लक्षणं विधीयते तर्हि तत्र प्रसिद्धं वर्तते व्यावृत्तिः व्यवहारो वा लक्षणस्य प्रयोजनं व्यावृत्तिः व्यवहारो वा लक्षणस्य प्रयोजनद्वयं प्रतिपादितं वर्तते एकं प्रयोजनमस्ति व्यावृत्तिः अपरं प्रयोजनं वर्तते व्यवहारः तर्हि व्यवहारस्य ग्रहणं प्रथमं कुर्मः यतोहि मुख्यं प्रयोजनं तु व्यावृत्तिः एव व्यवहारः अपि प्रयोजनम् इति वदन्ति अत्र केचन तथापि सन्ति ये वदन्ति व्यावृत्तिः एव लक्षणस्य प्रयोजनम् अस्तु द्वितीयमपि मतम् अस्ति व्यवहारः अपि लक्षणस्य प्रयोजनं तर्हि को नाम व्यवहारः व्यवहारो नाम शब्दप्रयोगः यदा वयं लक्षणं जानीमः गोलक्षणं शासनावत्त्वं गोलक्षणं तर्हि शासनां दृष्ट्वा अयं गौ इति अयं गौ इयं पृथिवी इत्यादि शब्दप्रयोगं व्यवहारं कर्तुं वयं शक्नुमः अतः लक्षणज्ञानेन लक्षणेन व्यवहारः भवति अतः व्यवहारः लक्षणस्य प्रयोजनम् इति एकं प्रयोजनम् अपरं प्रयोजनं मुख्यं प्रयोजनं व्यावृत्तिः व्यावृत्तिः लक्षणस्य प्रयोजनं तर्हि व्यावृत्तिशब्दस्य को अर्थः तर्हि व्यावृत्तिशब्दस्य अर्थः भवति व्यावृत्तिः इतरभेदानुमितिः इतरभेदानुमितिः एवम् अत्र भीतिः मास्तु अहं वदामि यथा एकम् उदाहरणम् अहं ददामि पर्वतः अग्निमान् धूमात् यद् अनुमानस्य बहु प्रसिद्धम् उदाहरणमस्ति यथा कश्चन जनः पर्वते गच्छति पर्वते धूमं पश्यति धूमं दृष्ट्वा सः अग्निः अनुमानं करोति पर्वतः अग्निमान् धूमात् एवं सर्वैः क्रियते अत्र किमस्ति
यह पर्वत यत्र साध्यस्य सिद्धि क्रियते सः पक्ष इति उच्यते। पक्ष तर्हि पर्वत पक्ष अस्माभिः ज्ञातव्यं। पर्वत पक्ष यः साध्यते सः साध्यः। पर्वते किं साध्यते? अग्नि साध्यते, अग्नि बह्नि साध्यते। अतः अग्नि साध्यः, अग्निमान् अस्ति। तत्र मदुपत्तेः उपत्तेः परित्यज्य अर्थः ग्राह्यः, प्रकृत्यर्थः ग्राह्यः अग्नि साध्यः। धूमात् इति पञ्चमे विभक्तिं परित्यज्य यः तस्य अर्थः धूमपदार्थः, धूमः हेतुः। यतोहि पर्वते किं दृश्यते? धूमः दृश्यते। यः दृश्यते यस्य ज्ञानम् अस्ति सः हेतुः। तेन धूमज्ञानेन वयम् अग्नेः ज्ञानं कुर्मः। तर्हि यस्य ज्ञानं कुर्मः, अग्निं साधयामः, यं साधयामः अग्निः साध्यते, तर्हि स एव साध्यः। यस्य अनुमितिर्भवति स साध्य। यत्र भवति, कुत्र पर्वते भवति, स पक्ष इति उच्यते। एवं सामान्यस्य अनुमानस्य उदाहरणम्। इदानीम् अत्र अस्माभिः किं करणीयमस्ति? व्यावृत्तेः व्यावृत्तिलक्षणस्य प्रयोजनं। व्यावृत्ति नाम इतरभेदानम् इति अत्र पश्यन्तु। अस्माभिः कृतं शासनाधिपत्तं गोलक्षणम्, एवं लक्षणं विहितं शासनाधिपत्तं गोलक्षणं। तर्हि शासनाधिमत्तं लक्षणं गोः लक्ष्यः। तर्हि लक्षणस्य प्रयोजनं किम्? इतरभेदानुमितिः, इतरभेदस्य अनुमिति। यथा पर्वते कस्य अनुमितिः भवति? अग्नेः अनुमितिः भवति, नाम अग्निः साध्यः। अत्रापि इतरभेदानुमितिः क्रियते नाम इतरभेदः साध्यः भवेत्। अहम् एकम् अनुमानं रचयामि। इदानीं किं कुर्मः? गौः इतरभेदवान् शासनावत्त्वात्। गौः इतरभेदवान् शासनावत्त्वात्, एवम् अनुमानमस्ति। यथा अत्र अस्ति पर्वतः अग्निवान् धूमात्, एतद् उदाहरणमस्ति। अत्र पर्वतः अस्ति पक्षः, अग्निः वर्तते साध्यः, धूमः वर्तते हेतुः। तथैव अत्र किम् अस्ति? गौः भवति पक्षः, गौ अस्ति अस्माकं पक्षः। इतरभेदः भवति अस्माकं साध्यः। इतरभेदवान् अस्ति मधुप्रत्ययः त्याज्य, इतरभेदः साध्यते। नाम गौः इतरेभ्यः भिन्नः वर्तते। गौः इतरेभ्यः इतरेभ्यः पशुभ्यः, मनुष्येभ्यः वा, घटपटादिभ्यः वा, अश्वेभ्यः वा भिन्नः वर्तते। कुतः? शासनावत्त्वात्। तर्हि शासनावत्त्वम् अथवा शासन अस्माकं हेतुः वर्तते। यथा धूमं दृष्ट्वा वयम् अग्निः अनुमानं कुर्मः पर्वते, तथैव पशुविशेषे शासनां दृष्ट्वा इतरभेदस्य अनुमानं वयं कुर्मः। यदा वयं जानीमः शासनावत्त्वं गोः लक्ष्यं, तदा वयं गोः इतरभेदवान् शासनावत्त्वात् इति अनुमानं कर्तुं शक्नुमः। अपरम् उदाहरणम् अहं दर्शयामि। एवम् अत्र तु यत् पक्षः अत्र अस्ति गौः, साध्यः अस्ति इतरभेदः, हेतुः अस्ति शासनावत्त्वम्। अत्र पश्यन्तु, सर्वत्र अस्माभिः किं कार्यं करणीयम् इति चेत्, अस्माभिः कस्य लक्षणं विहितं? गोः शासनादिमत्त्वं गोः लक्षणम् इति अस्माभिः कृतं वर्तते। तर्हि लक्ष्यीभूतः कः? गौ। यः लक्ष्यीभूतः पदार्थः स एव पक्षः भवति। इदं सूत्रमस्ति, फार्मुला, सर्वत्र इदं कार्यं करोति। लक्ष्यः कः अस्ति? गौ। लक्ष्य एव पक्षस्थाने स्थापनीय। यः लक्षणमस्ति शासनादिमत्त्वं स एव हेतुः भवति। अब साध्यं किं भवति? साध्यः सर्वत्र इतरभेदः। एवम् उदाहरणान्तरं वदामि, अन्यत् उदाहरणं। यथा गन्धवत्त्वं पृथिव्या लक्षणम्, अत्र पश्यन्तु, अत्र गन्धवत्त्वं पृथिव्या लक्षणं। तर्हि अत्र लक्ष्यः, लक्ष्यः पृथिवी, लक्षणं गन्धवत्त्वं। तर्हि अस्माभिः वयम् इदानीम् अनुमानं कुर्मः, पृथिवी इतरभेदवती गन्धवत्त्वात्, पृथिवी इतरभेदवती गन्धवत्त्वात् इति वयम् अनुमानं कुर्मः। अहं किञ्चित् पक्षः अत्र पृथिवी इतरभेदवती गन्धवत्त्वात् इति वदामः। अत्र पक्षः कः? पक्षः पृथिवी। साध्यः इतरभेद वत्ति अस्ति खलु, मत्प्रत्ययः त्याज्यः, इतरभेदः अस्माभिः साध्यते। पृथिवी इतरेभ्यः जलादिभ्यः भिन्ना वर्तते इति अस्माभिः साधनीयं वर्तते, यतोहि पृथिव्यां गन्धवत्त्वं वर्तते। तर्हि साध्यः इतरभेदः, हेतुः गन्धवत्त्वं। तर्हि अस्माभिः यत् लक्षणं निर्मितं, तस्मिन् लक्षणे गन्धवत्त्वं पृथिव्या लक्ष्यम् इत्यत्र यः लक्ष्यीभूतः, लक्ष्यीभूता पृथिवी, सा पृथिवी अत्र अनुमाने पक्षीभूता, लक्ष्यीभूता पृथिवी अनुमाने पक्षीभूता। यच्च लक्षणं गन्धवत्त्वं तत् अस्माकं लक्षणे हेतुभूतं, गन्धवत्त्वं हेतुः, इतरभेदः साध्यः। तर्हि पृथिवी इतरभेद, पृथिवी इतर, कोऽपि स्क्रीन् मध्ये किमपि करोति तद् मास्तु।
पृथ्वी पक्ष साध्य इतर वेद हेतु गंधवत्म तरी पृथ्वी इतर भिन्न गंधवत्वाद एवं रीत्या यत्र कुत्रापि भवन्तः लक्षण जानन्ति लक्षणानन्तरं किं कुर्वन्तु लक्षणं हेतुकृत्य लक्ष्यं पक्षीकृत्य इतर भेदं साध्यं कुर्वन्तु तदेव इतर वेदानुमिति व्यावृत्ति लक्षणस्य प्रयोजनम् इति द्वितीयं प्रयोजनम् एवं तर्हि प्रथमं लक्षणस्य प्रयोजनं व्यवहारः द्वितीयं लक्षणस्य प्रयोजनं व्यावृत्तिः इदानीम् अग्रे गच्छामि मन्ये तत्र अवगतमेव भवेत् भवद्भिः सर्वैः एकम् इदानीं समन्वयपद्धतिं चर्चयामः लक्षणसमन्वयपद्धति लक्षणसमन्वयः कथं विधीयते तदर्थम् अहम् एकं प्रसिद्धम् उदाहरणं स्वीकरोमि यथा आरम्भे कश्चन बालकः आगच्छति तर्कसङ्ग्रह पठनार्थं तदा बालकस्य लक्षणम् अस्माभिः पाठ्यते प्रथमम् एवं पदकृते टीकायां प्रथमतः एव तर्कसङ्ग्रहे लिखितं वर्तते अधीतव्याकरणकाव्यकोशत्वेषति अनधीतन्यायशास्त्रत्वं बालकस्य लक्षणं तर्हि बालकः लक्ष्यः अस्माभिः ज्ञातव्यं वर्तते लक्ष्यं किमस्ति लक्ष्यं किमस्ति तर्हि अधीतव्याकरणकाव्यकोशत्वेषति अनधीतन्यायशास्त्रत्वम् इति लक्षणमस्ति लक्ष्यं किमस्ति बालकः लक्ष्यः बालकशब्देन अर्थ अत्र कः ग्राह्य बालकः नाम अन्नम् अटेन तत्र दीपिकायां लिखितं वर्तते ग्रहणधारणपटुर्बालः यः ग्रहणं कर्तुं शक्नोति यः अध्यापकेन पाठितः विषयः तं विषयं ग्रहणं कर्तुं शक्नोति पुनश्च धारणमपि कर्तुं शक्नोति अभ्यासेन धारणमपि कर्तुं शक्नोति स तथाविधः ग्रहणधारणपटुः बालः अतः बालकपदेन वयसा बालकः नैव ग्राह्यः कीदृशः बालकः ग्राह्यः येन व्याकरणं काव्यं कोशं च व्याकरणं काव्यकोशाः येन अधीताः येन च न्यायशास्त्रं नाधीतं तथा भूतः जनः अत्र बालकपदेन गृह्यते तर्हि लक्षणं किमस्ति अधीतव्याकरणकाव्यकोशत्वेषिति अनधीतन्यायशास्त्रत्वम् अस्मिन् लक्षणे दलद्वयं वर्तते विशेषणदलं विशेषदलं च सर्वत्र दलद्वयं भवति इति नियमः नास्ति परन्तु अत्र अस्ति विशेषणदलं सति इत्यस्मात् पूर्वं यद् आगच्छति प्रथमं तद् विशेषणदलं तत् परं यद् आगच्छति तद् विशेषदलं तर्हि अधीतव्याकरणकाव्यकोशत्वम् इति विशेषणदलम् अनधीतन्यायशास्त्रत्वम् इति विशेषदलं बालकः इति लक्ष्यीभूतः इदानीं पश्यन्तु यदा अस्माकं हस्ते अस्माकं सम्मुखं लक्षणम् आगच्छति तदा अस्माभिः सर्वप्रथमं किं करणीयं लक्षणसमन्वयः विधेयः किं करणीयं लक्षणसमन्वयः तर्हि लक्षणसमन्वयः कथं विधीयते तर्हि पश्यन्तु लक्षणसमन्वयः कथं विधेयः इति चेत् लक्षणं गत्वा लक्ष्ये तिष्ठेत् इदं ज्ञातव्यं लक्षणं सर्वदैव लक्ष्यस्य धर्मः भवति यतो हि लक्षणस्य लक्षणं किमुक्तम् अस्माभिः असाधारणधर्मो लक्षणम् असाधारणधर्मः नाम लक्षणं सर्वदैव लक्ष्यस्य असाधारणधर्मः भवति अर्थात् लक्षणं लक्ष्ये गत्वा तिष्ठेत् तर्हि अस्माकं कार्यं किं लक्षणं लक्ष्ये गत्वा तिष्ठेत् तत्र स्थापयामः तर्हि दलद्वयं वर्तते प्रत्येकं दलं स्वीकुर्मः प्रथमं दलं किमस्ति अधीतव्याकरणकाव्यकोशत्वम् अस्माकं लक्ष्यः कः अस्ति बालकः इदानीम् अस्माभिः द्रष्टव्यम् अधीतव्याकरणकाव्यकोशत्वं बालके अस्ति न वा इदानीम् अहम् एकं प्रश्नं पृच्छामि भवन्तः मनसि एव उत्तरं यच्छन्तु लेखनं मास्तु अधीतव्याकरणकाव्यकोशत्वं कुत्र वर्तते तर्हि भवद्भिः बहुभिः चिन्तितं भवेत् अधीतव्याकरणकाव्यकोशत्वं बालके वर्तते एवं सत्यम् उक्तं परन्तु प्रथमतः तथा न वक्तव्यं प्रथमतः किं वक्तव्यम् अधीतव्याकरणकाव्यकोशत्वम् अधीतव्याकरणकाव्यकोशे वर्तते एव वक्तव्यम् इयं रीतिः अस्ति एवं रीत्या अवगच्छामः तर्हि सारल्यं भवति यतोहि इदानीं तु अर्थः अवगतः सरलविषयः किन्तु यदा ग्रन्थकारः क्लिष्टं लक्षणं रचयति तदा तु ज्ञानं न भवति बालकः लक्ष्य इति तदा तु झटिति ग्रहणं कर्तुं नैव शक्यते अतः अनेन मार्गेण गम्यते तर्हि सौकर्यं भवति अधीतव्याकरणकाव्यकोशत्वं कोऽपि वदति बालके अस्ति इति परन्तु तथा न गन्तव्यं वयं किं कुर्मः अधीतव्याकरणकाव्यकोशत्वं कुत्र अस्ति इति प्रश्नस्य उत्तरं भवति अधीतव्याकरणकाव्यकोशत्वम् अधीतव्याकरणकाव्यकोशे भवति घटत्वं कुत्र भवति घटत्वं घटे पटत्वं पटे गन्धत्वं गन्धे गन्धवत्वं गन्धवति पृथिवीत्वं पृथिव्याम् एवं त्वम् अस्ति खलु यस्य भावः त्वप्रत्ययक्रियतः अधीतव्याकरणकाव्यकोशत्वम् अधीतव्याकरणकाव्यकोशे वर्तते इदानीं प्रश्नः आगतः कः अधीतव्याकरणकाव्यकोशः इदानीं तर्हि इदानीं व्याकरणञ्च काव्यञ्च कोशश्च इति व्याकरणकाव्यकोशाः अधीताः व्याकरणकाव्यकोशः अनेन सह अधीतव्याकरणकाव्यकोशः तथा जनः अधीतव्याकरणकाव्यकोशः नाम तथा जनः
येन जनेन व्याकरणं काव्यं कोशाश्च अधीताः। तर्हि इदानीं भवति बालकः यत् सर्वसङ्ग्रहपठनार्थम् आगच्छति येन सर्वं व्याकरणं पठितं न भवति, सः काव्यमपि सम्यक् न जानाति, कोशादिकमपि न पठति, तर्हि कथं लक्षणसमन्वयः स्यात्? तदा अत्र व्याकरणं पठति पठितमस्ति इत्यस्य तात्पर्यं किमस्ति? सः सामान्यतः षष्ठी चतुर्थी इति विभक्त्यर्थं जानाति, सर्वथा यः भाषामपि एव न जानाति तस्य कृते न्यायशास्त्रं नास्ति एव। अतः किञ्चित् किञ्चित् व्याकरणं किमपि व्याकरणं जानाति, प्रकृतिप्रत्ययविभागं जानाति, षष्ठी चतुर्थी विभक्त्यर्थं जानाति। श्रूयते मम शब्दः अत्र किञ्चित् अनस्टेबल् इति सन्देशः मया प्राप्तः। इदानीं ध्वनिः श्रूयते? आम्, अधीत व्याकरणमपि पठितमस्ति। कोशः पठितः नाम पर्यायवादिशब्दानां विषये सामान्यपरिचयः तस्य अस्ति, भूर्भूमिर् इत्यादि। एवं काव्यं पठितं नाम अन्वयादिकं कथं भवति इत्यादि ज्ञानविषये अस्ति। अर्थात् सामान्यतः संस्कृतभाषायाः प्रारम्भिकम् अद्य ज्ञानविषये अस्ति, स एव अधीतव्याकरणकाव्यकोशः। तथा भूतः बालकः अस्माकं लक्ष्यीभूतः, तस्मिन् बालके अधीतव्याकरणकाव्यकोशत्वं वर्तते। अतः लक्ष्ये लक्षणस्य विशेषणदलं गतम्। इदानीं विशेषदलं किमस्ति? विशेषदलमस्ति अनधीतन्यायशास्त्रत्वम्। अनधीतन्यायशास्त्रत्वं तु अनधीतन्यायशास्त्रत्वं कुत्र वर्तते? तर्हि वक्तव्यम् अनधीतन्यायशास्त्रत्वम् अनधीतन्यायशास्त्रे वर्तते। अनधीतन्यायशास्त्रशब्दस्य को अर्थः? न अधीतम् अनधीतं न्यायशास्त्रम् येन, स अनधीतन्यायशास्त्र येन जनेन न्यायशास्त्रं न अधीतं स जन अनधीतन्यायशास्त्रः, तस्मिन् अनधीतन्यायशास्त्रत्वं वर्तते। अस्माकं यः लक्ष्यीभूतः बालकः यः न्यायशास्त्रं पठितुम् इच्छति आरम्भतः, तेन न्यायशास्त्रं न अधीतम् इति रीत्या तस्मिन् लक्ष्ये अनधीतन्यायशास्त्रत्वमपि वर्तते। इदानीं किं कृतम्? अस्माकं लक्ष्यीभूतः बालकः, तस्मिन् बालके अधीतव्याकरणकाव्यकोशत्वम् अपि वर्तते, अनधीतन्यायशास्त्रत्वमपि वर्तते, विशेषणदलमपि विद्यते। विशेषदलमपि विद्यते नाम लक्षणं गत्वा लक्ष्ये तिष्ठति, अयमेव लक्षणसमन्वयः इति उच्यते। तत्र यत्र कुत्रापि अस्माकं हस्ते यदा लक्षणम् आगच्छति तदा सर्वप्रथमम् अस्माभिः लक्षणसमन्वयः विधेयः। इदानीं कृतं, तदनन्तरं किं करणीयं? लक्षणसमन्वयानन्तरं किं करणीयं? तर्हि लक्षणसमन्वयानन्तरं सर्वदैव पदकृत्यं करणीयं। पदकृत्यम् अथवा दलकृत्यं, कृत्यं नाम प्रयोजनम्। अस्य पदस्य किं प्रयोजनम्? अस्य दलस्य किं प्रयोजनम् इति प्रश्नः विधेयः। यथा अहमत्र वदामि, अत्र एकः प्रश्नः आगतः, तत्र शिष्येन तत्र पृष्टं, भो आचार्यः, बालकस्य लक्षणं भवती उक्तम् अधीतव्याकरणकाव्यकोशत्वशीति अनधीतन्यायशास्त्रत्वं, किमर्थम् एवं लक्षणं? केवलम् अधीतव्याकरणकाव्यकोशत्वं बालकस्य लक्षणम् एतावदेव भवतु, किमर्थम् अनधीतन्यायशास्त्रत्वम् उच्यते? अनधीतन्यायशास्त्रत्वं मास्तु। एवं प्रश्नः विधेयः, अस्माकं या भारतीया परम्परा अस्ति, बालकः यः प्रथमं पठितुम् आगच्छति तदा शिक्षकः एवं शिक्षयति, भो शिष्यः प्रश्नः विधेयः। इयम् अस्माकं परम्परा अस्ति। गुरुः यद् उच्यते तत्सर्वं श्रोतव्यं, नैव प्रष्टव्यं, केवलं कण्ठस्थीकरणीयम् इति परम्परा नासीत्। इदानीं कदाचित् तथा परम्परा आरब्धा वर्तते, सर्वं कण्ठस्थीकरणमेव, अत एव अस्माकं परम्परायाः ह्रासः जायमानः वर्तते। अतः प्रश्नः विधेयः, ये छात्राः प्रश्नं न कुर्वन्ति तेषाम् अवगतिर्न भवति, तेषां शास्त्रे प्रवेशः न भवति, बुद्धिः न वर्धते। प्रथमतैव अत्र अस्माकम् अत एव न्यायशास्त्रं किं? प्रथमतैव अस्माभिः उक्तं, मोहं रुणद्धि विमलीकुरुते च बुद्धिं, बुद्धिं विमलीकुरुते, कुतः प्रथमदिवसादेव शिक्षयति प्रश्नः विधेयः इति। तर्हि अयं प्रश्नः आगतः, अधीतव्याकरणकाव्यकोशत्वं बालकस्य लक्षणम् इति अस्तु, किमर्थम् अनधीतन्यायशास्त्रत्वं तन्मास्तु? तदा आचार्यः वदति, यदि एवं वदामश्चेत् व्यासादौ अधिव्याप्तिः। अत्रापि व्यासादौ अधिव्याप्तिः नाम व्यासे अधिव्याप्तिः नास्ति, दोष अधिव्याप्तिस्तु लक्षणे एव वर्तते, व्यासे लक्षणं गच्छति। इदानीं पश्यतु, अस्माकं लक्षणं किमस्ति? अधीतव्याकरणकाव्यकोशत्वं। कुत्र तिष्ठति तल्लक्षणम्? अधीतव्याकरणकाव्यकोशे। अस्माकं यः लक्ष्यीभूतः बालकः सः अधीतव्याकरणकाव्यकोशः अस्ति, तत् सम्यक्। किन्तु लक्ष्यवृत्तिः तिष्ठति अलक्ष्यवृत्तित्वं, यः अन्यः कश्चन विद्वान् अस्ति येन विद्वेषः सर्वं शास्त्रम् अधीतं, सोपि अधीतव्याकरणकाव्यकोशः वर्तते। अत्र व्यासः गृहीतः, व्यासः ऋषिः, तेन महर्षिणा सर्वं शास्त्रं पठितमस्ति, अतः सोपि अधीतव्याकरणकाव्यकोशः वर्तते।
तस्मिन् अपि अधीत व्याकरण काव्यकोशत्वं वर्तते। अतः इदं लक्षणं परन्तु व्यास अस्माकं लक्ष्यभूत नास्ति। अस्माकं लक्ष्यस्तु जिज्ञासु बालक अस्ति, व्यासस्तु विद्वान् अस्ति। अतः अलक्ष्ये लक्षणगमनात् अस्मिन् लक्षणे दोषः वर्तते अतिव्याप्ति। अतः एवं लक्ष्यं सम्यक् नास्ति, एवं लक्षणं वयं वक्तुं न शक्नुमः। अतः किं करणीयम्? अनैत न्यायशास्त्रत्वम् इत्यपि योजनीयं। तथा योजने सति व्यासेन न्यायशास्त्रमपि अधीतं वर्तते, सर्वं शास्त्रम् अधीतं वर्तते। अतः व्यासादौ अधीतन्यायशास्त्रत्वम् एव विद्यते, अनधीतन्यायशास्त्रत्वं न विद्यते इति लक्षणं तत्र न गच्छति। तर्हि अलक्ष्ये लक्षणं न गच्छति इति दोषः नास्ति, लक्ष्ये एव अस्माकं लक्षणं गच्छति, अलक्ष्ये तल्लक्षणं न गच्छति। इदं समाधानं जातम्। इदानीं द्वितीयप्रश्नः आगतः। इदानीं बालकः वदिष्यति, भो आचार्य, इदानीम् अधीतव्याकरणकाव्यकोशत्वं मास्तु, अनधीतन्यायशास्त्रत्वं बालकस्य लक्षणम् एतावदेव भवतु। तदा सम्यगेव अस्ति, यः अस्माकं लक्ष्यीभूतः बालकः सः अनधीतन्यायशास्त्रं वर्तते। येन न्यायशास्त्रं नाधीतं तस्य कृते शास्त्रम् आरब्धं वर्तते, अतः स एव अस्माकं लक्ष्यीभूतः। तर्हि लक्ष्ये लक्षणं गच्छति, इदानीं व्यासादौ लक्षणं न गच्छति, तर्हि किमर्थम् अधीतव्याकरणकाव्यकोशत्वम् इति पदम् इति प्रश्नः आगतः। तदा आचार्यः वदति, शिशौ अतिव्याप्ति, स्तनन्दये अतिव्याप्ति इति तर्कसङ्ग्रहे लिखितं वर्तते। शिशु अत्यन्तं बालकः, यः दुग्धपानं करोति, यः इदानीं शब्दस्य उच्चारणमपि कर्तुं न शक्नोति, तथाविधस्य सोपि बालकः व्यवहारे बालकशब्देन सोपि गृह्यते। किन्तु अत्र बालकपदेन यस्य बालकस्य लक्षणम् अस्माभिः स्वीक्रियते, सः बालकः सः शिशुः नास्ति, सः लक्ष्यीभूतः बालकः नास्ति। सः यद्यपि भाषायां बालकपदेन उच्यते, किन्तु अस्माकं लक्ष्यीभूतः नास्ति, स च अलक्ष्यीभूतः वर्तते। तर्हि अलक्ष्ये शिशौ स्तनन्दये, यः इदानीं शब्दमपि वक्तुं न जानाति, सोपि अनधीतन्यायशास्त्रो वर्तते। तस्मिन्नपि बालके अनधीतन्यायशास्त्रत्वं विद्यते। केवलं बालकेन पशुषु अपि वयं वक्तुं शक्नुमः, पशवः ये सन्ति पशुः अपि न्यायशास्त्रं पठितं नास्ति, तत्रापि अनधीतन्यायशास्त्रत्वं वर्तते। अतः पशवः अपि लक्ष्यान्तर्गताः न सन्ति इति कृत्वा अलक्ष्ये अपि लक्षणं गच्छति इति शिशौ अतिव्याप्तिर्भवति। तादृश अतिव्याप्तिदोषस्य निवारणार्थम् अस्माभिः किं करणीयम्? अधीतव्याकरणकाव्यकोशत्वम् इति पदं पुनः योजनीयं। तर्हि शिशुभिः पशुभिः व्याकरणशास्त्रं नाधीतं, काव्यं नाधीतं, कोशः नाधीतः इति तेषु अधीतव्याकरणकाव्यकोशत्वं न विद्यते। अतः बालकस्य लक्षणं भवति अधीतव्याकरणकाव्यकोशत्वे सति अनधीतन्यायशास्त्रत्वं बालकस्य लक्षणम्। एवं लक्षणस्य अस्माभिः चर्चा कृता। असाधारणधर्मोलक्षणं, दोषत्रयरहितो धर्मोलक्षणम्, अव्याप्ति अतिव्याप्ति असम्भवस्य चर्चा अस्माभिः कृता, उदाहरणानि स्वीकृतानि, लक्षणस्य प्रयोजनं किम् इति अस्माभिः उक्तं, लक्षणसमन्वयः कथं करणीयः इति उक्तम्। इदानीं गन्धवत्वं किञ्चित् क्षणद्वये अहं समापयामि। वस्तुतः मम अत्र उद्देश्यम् आसीत् सम्बन्धस्यापि किञ्चित् भवेत् इति सन्दीप महोदय उक्तः आसीत्, किन्तु लक्षणम् इति अत्यन्तं महत्त्वपूर्णविषयः, एतावत् वक्तव्यम्। इदानीं गन्धवत्वं पृथिव्या लक्ष्यमिति अस्ति, अस्माभिः चर्चितं, परन्तु अत्र पुनः प्रश्नः आगच्छति, गन्धस्तु भौमहोदयः, गन्धस्तु जलादौ अपि वर्तते, सुगन्धिजलं भवति कुत्रचित्, कुत्रचित् दुर्गन्धिजलं भवति। भवान् वदति गन्धवत्वं पृथिव्या लक्षणं, तर्हि गन्धस्तु जलादौ अपि वर्तते, तर्हि तु अस्मिन् लक्षणे दोषः अस्ति, अतिव्याप्तिदोषः, कथमिदं निर्दिष्टं लक्षणम् इति प्रश्नः अत्र आगच्छति एव, प्रश्नः करणीयः एव। तदा आचार्यः वदिष्यति, पृथिवीसम्बन्धसत्त्वे गन्धप्रतीतिसत्त्वं जलादौ गन्धस्य प्रतीतिः सर्वथा एव भवति वा? नैव भवति। कदा भवति? यथा पृथिव्याः सम्बन्धः तत्र वर्तते। किं यदि सुगन्धिपृथिवी पृथिव्याः सम्बन्धो वा वर्तते, दुर्गन्धिपृथिव्याः सम्बन्धो वा वर्तते, तर्हि अयम् अन्वयव्यतिरेकः, तत्सत्त्वे तत्सत्त्वम् अन्वयः, तदभावे तद्भावव्यतिरेकः। पृथिवीसम्बन्धसत्त्वे गन्धप्रतीतिसत्त्वं, यत्र पृथ्वीसम्बन्धः अस्ति जलादौ वायुवादौ, तत्र गन्धप्रतीतिर्भवति, यत्र पृथ्वीसम्बन्धः न भवति तत्र गन्धप्रतीतिः अपि न भवति इति रीत्या किं ज्ञायते? जलादौ यद्यपि गन्धप्रतीतिर्भवति, किन्तु जले या गन्धस्य प्रतीतिः, सः गन्धः जलस्य गन्धः नास्ति, पृथिव्या एव गन्धौ वर्तते। वायौ अपि कदाचित् गन्धस्य पुष्पवाटिकातः वायुः प्रभवति, तस्यां वायौ गन्धस्य या प्रतीतिर्जायते, सा प्रतीतिः यद्यपि वायौ यदि प्रतिभाति, किन्तु वायौ गन्धः नास्ति, पृथिव्या एव तत्र पुष्पपरागाणां गन्धः अस्ति इति वयं वक्तुं शक्नुमः। गन्धः पृथिव्यामेव वर्तते, जले नास्ति, वायौ अपि नास्ति, अतः तत्र कश्चन दोषः नास्ति। किन्तु अयम् अत्र एकः पुनः प्रश्नः आगच्छति,
सर्वाधार काल इति एक नियम भवति। सर्वाधार काल, काल सर्वाधार, काले सर्वं जगत् तिष्ठति, तर्हि सर्वस्य आधार काल, सर्वं जगत् काले तिष्ठति, तर्हि गन्धोऽपि काले तिष्ठति, तर्हि गन्धवान् यथा पृथिवी, गन्धवती यथा पृथिवी, तथैव गन्धवान् कालोऽपि भवति। तर्हि गन्धवत्वं कुत्र अस्ति? लक्षणं काले। अतः काले लक्षणगमनात् अस्यां अस्मिन् लक्षणे अतिव्याप्तिदोषः इति प्रश्नः आगच्छेत्, आगच्छेदेव तदा किं वक्तव्यं? तदा वक्तव्यं भवति वायुसम्बन्धेन गन्धवत्वं पृथिव्या लक्षणम्। शब्दः श्रूयते? इदानीं पुनः अत्र मम मेसेज् आगतम्। सर्वाधार काल सर्वाधार वर्तते इति कृत्य काले सर्वं तिष्ठति, अर्थात् गन्धोऽपि वर्तते, तर्हि गन्धवत्वं काले अस्ति, तदा वक्तव्यं समवायसम्बन्धेन गन्धवत्वं पृथिव्या लक्षणं। गन्धसमवायसम्बन्धेन, यतो हि गन्धगुणः पृथिव्यां गन्धसमवायसम्बन्धेन तिष्ठति। कालः सर्वाधारः, किन्तु कालस्य एकः विशिष्टः सम्बन्धः भवति। सम्बन्धपरिचयः अहं पश्चात् वक्ष्यामि, अद्य तु समयः तद् न भविष्यति। कालस्य एकः विशिष्टः सम्बन्धः अस्ति, तस्य सम्बन्धस्य नाम अस्ति कालिकसम्बन्धः, कालिक। तर्हि सर्वाधारकालः केन सम्बन्धेन? कालिकसम्बन्धेन। सर्वं काले तिष्ठति, किन्तु कालिकसम्बन्धेन तिष्ठति। गन्धः अपि काले तिष्ठति, केन सम्बन्धेन तिष्ठति? कालिकसम्बन्धेन तिष्ठति। अतः गन्धवत्वं यद्यपि काले अस्ति, सम्यक् उक्तं भवता, किन्तु समवायसम्बन्धेन गन्धवत्वम् इति एवं लक्षणं क्रियते चेत् समवायसम्बन्धेन गन्धः पृथिव्याम् एव वर्तते, काले न वर्तते इति रीत्या। एवं या रीतिः अस्ति सा परिष्कारपद्धतिः इति उच्यते, शनैः शनैः परिष्कारः विधीयते। एतावत् वस्तुतः अद्य पर्याप्तम् अस्ति, परन्तु अहं किञ्चित् यः ह्यस्तनदिवसे एकः प्रश्नः आसीत् तस्य प्रश्नस्य उत्तरार्थम् इदम् अहं वदामि। एतद् व्याख्यानं सर्वेषां कृते नास्ति, ये प्रारम्भिकाः सन्ति तेषां कृते नास्ति, ये नावगच्छन्ति येषां बुद्धौ नागतं ते अपि चिन्तां तैः चिन्ता न करणीया, ये हि अवबुध्यते तेषां कृते तु अस्तु एव। ह्यस्तनदिवसे एकः प्रश्नः आसीत् अन्तिमे, उत्पन्नं द्रव्यं क्षणं निर्गुणं निष्क्रियञ्च तिष्ठति इति न्यायः वर्तते। तर्हि उत्पत्तिकालीन घटे, उत्पत्तिकालीन पृथिव्यां गन्धः नास्ति, तर्हि गन्धवत्वं लक्षणं पृथिव्यां न गच्छति, अव्याप्तिदोषः भवति इति प्रश्नः आसीत्। तस्य प्रश्नस्य उत्तरं मया उच्यते, तदर्थमेव लक्षणपरिष्कारः अस्माभिः विधीयते। गन्धसमानाधिकरणद्रव्यत्वव्याप्यजातिमत्वं पृथिव्या लक्षणम्। अहं बहु विस्तरेण न गच्छामि, यतोहि यः यस्य अवगतिर् अस्ति स एव अवगच्छेत्, सर्वेषां कृते नास्ति। गन्धः कुत्र अस्ति? गन्धसमानाधिकरणद्रव्यत्वव्याप्यजाति। गन्धः घटे अस्ति, कस्मिन् घटे? यस्मिन् घटे गन्धः अस्ति, न तु उत्पत्तिकालीन घटे, स्थितिकालीन घटे यस्मिन् घटे गन्धः प्रतीयते, सः घटः गन्धाधिकरणं, तत्र वर्तमानः द्रव्यत्वव्याप्या जाति, द्रव्यत्वस्य न्यूनदेशवृत्ति जाति, पृथ्वीत्वजाति, तादृश पृथ्वीत्वजातिमत्वं सम्पूर्णपृथिव्यां वर्तते इति रीत्या तत्र दोषस्य वारणं भवति। अतः यः येन महोदयेन प्रश्नः कृतः सः मन्ये एतस्य विषये जानाति इति, तस्य समाधानमपि जातमेव स्यात्। इदानीं मन्ये एतावत् पर्याप्तं वर्तते। इदानीम् अत्रैव अहं समापयामि, प्रश्नाः सन्ति चेत् भवन्तः कुर्वन्तु। ओं नमो नमः।